सप्ताशीतितमं दशकम् 87 कुचेलोपाख्यानम्। कुचेलनामा भवतः स तीर्थ्यताम् गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनाधिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नोचित्तजयं समेयुषी कदाचिदूचे बतवृत्तिलब्धये रमापतिः किन्न सखा निषेव्यते इति ऋतोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवाति सम्भावनया तु किं पुनः प्रपूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादत प्रगृह्य मुष्टौ सुकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बतापरेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् किं मार्गविभ्रंश इति भ्रमञ्छनम् गृहं प्रविष्टः सददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणा महाद्भुताम् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान्। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्री गुरुवायूरप्पा शरणं श्री हरये नमः।